अस्याम् ई-पाठशालायां भवतां भवतीनां च हार्दं स्वागतम्। अहमस्मि डॉक्टर अशोक थपलियालः, राष्ट्रीयसंस्कृतसंस्थान भोपालपरिसरतः। अद्य वयम् अस्याम् ई-पाठशालायां ज्योतिषवास्तुशास्त्रयोः सम्बन्धविषये किञ्चित् पठिष्यामः। अस्मिन् संसारे सर्वे जनाः सुखमेव अभिलषन्ति, ननु कदाचित् दुःखं। तत्र सुखदुःखं तु कर्मविपाकानुसारेण भवति इति वैदिकचिन्तने सम्प्राप्यते। यथोक्तम् अस्ति, अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभम्। तत्र ज्योतिर्विदां मतम् अस्ति यत् कर्मविपाकानुसारेण सञ्चित प्रारब्ध क्रियमाणानुसारेण यत् शुभाशुभम् अस्ति तत्सर्वं जन्मपत्रिका व्यनक्ति। एवमेव दशाविपाकानुसारेण प्रारब्धस्य ज्ञानं भवति। क्रियमाणकर्मणः शुभाशुभं तु ग्रहगोचरीय स्थितिवशात् व्यक्तं भवति। तत्र ग्रहप्राप्तियोगः, ग्रहसुखयोगादयः सन्ति। येषां ज्ञानं विना वास्तुसुखस्य कल्पना भवितुं न अर्हति। अतः अद्य वयम् अस्मिन् पाठ्यक्रमे सर्वप्रथमं कुण्डलीनिर्माणस्य विधिं ज्ञास्यामः। ज्योतिषाम् अर्थात् आकाशस्थ ज्योतिर्मयपिण्डानां, ग्रहाणां, नक्षत्रादीनां च बोधकं शास्त्रं ज्योतिषम् इति परिभाषया ज्योतिषशास्त्रस्य अधीनः भूगर्भ, भूगोल, खगोल, मनोविज्ञान, जीवविज्ञान, रसायनविज्ञान प्रभृतयः अनेकविधविषयाः समागच्छन्ति। तत्र ज्योतिषशास्त्रस्य सिद्धान्तसंहिता होरारूपः मुख्यतया त्रयः स्कन्धाः सन्ति। सिद्धान्तज्योतिषप्रभागे कालगणना, व्यक्ताव्यक्तगणितौ, ज्यामितिः, दिग्देशकालानां विचारः, ग्रहनक्षत्रादीनां गतिस्थित्यादिनिरूपणं, वेदयन्त्रादीनां प्रयोगविमर्शः इत्यादयः विषयाः समुपलभ्यन्ते। वस्तुतः अयं स्कन्धस्तु गणितात्मको भवति। होरास्कन्धे मनुष्यस्य वैयक्तिकरूपे जन्मकुण्डल्याधारेण शुभाशुभकथनं प्राप्यते। संहितास्कन्धे समष्टिरूपेण शुभाशुभकथनं भवति। तत्र सिद्धान्तहोरेतिरिच्य प्रायः सर्वेषां विषयाणां समावेशः सन्दृश्यते। तेषु ग्रहचार, पश्वादीनाम् अंगलक्षण, स्वप्न, शाकुन, वास्तु, शयनासनादिलक्षण प्रभृतयः विषयाः प्रमुखाः सन्ति। ज्योतिषशास्त्रं तु आवैदिककालादेव मानवस्य जीवनपथप्रदर्शकरूपे सन्दृश्यते। वाजसेनेय संगीतोक्तमन्त्रौ प्रज्ञानाय नक्षत्रदर्शनं यादशे गणकं स्पष्टरूपेण अस्य समर्थनं कुरुतः। वैदिकवाङ्मये, पुराणेषु, महाकाव्यादिषु च यत् किमपि अस्य विषये प्राप्यते तत्सर्वं ज्योतिषस्य वैज्ञानिकस्वरूपं, व्यवहारिकोपादेयतां च संसूचयति। ज्योतिषशास्त्रस्य सूर्याद्यष्टादशप्रवर्तकान् अतिरिच्य आर्यभटः, वराहमिहिरः, कल्याणवर्मा, भास्कराचार्यः, लल्लः, श्रीपतिः, श्रीधरः, गणेशदैवज्ञः, कमलाकरः, मुनीश्वरः, वापुदेवशास्त्री, सुधाकरद्विवेदी, शङ्करबालकृष्णदीक्षितः, केतकरः इत्यादयः प्रमुखाः ज्योतिर्विदः आसन्। येषाम् अस्य शास्त्रस्य संरक्षणे, संवर्धने च महद्योगदानं वर्तते। ज्योतिषशास्त्रे जन्मकुण्डल्याः का आवश्यकता इति विषये किञ्चित् वक्ष्यामः। ज्योतिषशास्त्रस्य मुख्यप्रयोजनं तु मनुष्याणां कृते शुभाशुभस्य पूर्वानुमानम् अथवा फलकथनम् अस्ति। ज्योतिषशास्त्रस्य होरासंहितयोः फलकथनविधिः निरूपितो वर्तते, परन्तु होरास्कन्ध एव व्यष्टरूपेण मनुष्यस्य जन्मकुण्डलीम् आधारीकृत्य शुभाशुभविवेचनं भवति, येन मानवः स्वजीवने समागतानां शुभाशुभानां विषये अवगतो भवति। भाविदुःखानां ज्ञानेन सह दत्तावधानो भूत्वा तेषां निराकरणे मणिमन्त्रौषधि प्रवृत्त्युपचारे प्रवृत्तो भविष्यति। अतः आचार्यवराहमिहिरः कथयति, यदुपचितमन्यजन्मनि तस्य शुभाशुभकर्मणः पङ्क्तिं व्यञ्जयति शास्त्रमेतत् तमसि द्रव्याणि दीप इव। वस्तुतः जन्मकुण्डली माध्यमेनैव मनुष्यः समागतानां घटनानां पूर्वानुमानं कृत्वा दुःखदूरीकरणार्थं यतते। सुखे चाभिवृद्धिं कृत्वा सहर्षं जीवनं यापयति। अप्यनेन माध्यमेन जातकस्य अरिष्टादिविचारः, सूतिकाद्यवस्था ज्ञानं च भवति, येन दान मंत्र जपादि प्रयोगेण शिशुः तज्जनन्यादीनां च प्राणरक्षा अपि भवितुं शक्यते। समुचितकाले अर्थार्जनं कृत्वा जातकः सुखी भविष्यति। विपत्काले च तद्रक्षोपायं कृत्वा कष्टान् दूरीकर्तुं शक्यते। अतः जातकशास्त्रस्य महत्त्वम् एवं भणति आचार्य कल्याणवर्मा।
अर्थार्जने सहाय पुरुषाणाम आपद अर्णवे पूतः यात्रा समये मंत्री जातकाम अपहा नास्त्यपरः। जन्मकुंडली तो जातकस्य कर्मफलानां दर्पणमिव शोभते। कदा राजयोगः प्राप्स्यते, कदा जीवने रोगाप्तिः संभाव्यते, कदा गृहप्राप्तियोगः। एतादृशानां प्रश्नानां समुचितमुत्तरं केवलं कुण्डलिस्थग्रहाणां भावराष्ट्रादिषु संस्थितिवशादेव संभवति। ग्रहै संसूचितानां संसूचिष्यमाणानाम् अरिष्टादिदुःखप्राप्तिकालं ज्ञात्वा मणिमन्त्रौषधिरूपैः उपचारैः तेषाम् अपनोदनं भवितुं शक्यते। अतः ज्ञानमिदं तु पुरुषार्थसाधनाय दुःखविघातनाय च प्रचोदयति। जन्मकुण्डल्यः निर्माणं यदि अशुद्धरूपेण भविष्यति तदा तु फलादेशः कथं सत्यं भवितुं शक्यते। अतः ज्योतिषशास्त्रे जन्मकुण्डल्यः शुद्धनिर्माणाय एव पञ्चाङ्गशोधनं कुर्वन्ति विद्वांसः। पञ्चाङ्गपत्रकबलेनैव जन्मकालिकग्रहस्थितिः सम्यक् रूपेण अवबुध्यते। अतः कथयितुं शक्यते ज्योतिषशास्त्रस्य परमोद्देश्यस्य प्राप्तिः जन्मकुण्डलीद्वारा एव सम्भाव्यते। अस्मात् कारणादेव समाजे ज्योतिषस्य तात्पर्यं फलनकथनमात्रम् अस्ति। यः ज्योतिर्विद् सिद्धान्त संहिता वास्तुप्रभृतीनि ज्योतिषस्य अंगानि ज्ञात्वा अपि जन्मकुण्डल्यादिद्वारा फलकथने सक्षमो नास्ति, स कथमपि समाजे सम्मानस्य अधिकारी न भवति। अतः स्पष्टं यत् ज्योतिषशास्त्रे जन्मकुण्डल्यः अत्यन्तं महत्त्वपूर्णस्थानं वर्तते। जन्मकुण्डली निर्माणस्य केचन मुख्यसिद्धान्ताः सन्ति। तेषां गणितीयनियमानां परिपालनम् आवश्यकं। येषां सम्यक् परिपालनेनैव शुद्धकुण्डल्यः निर्माणं भवितुं शक्यते। अपि च तन्निर्माणार्थं जन्मस्थानस्य, जन्मदिनाङ्कस्य, जन्मसमयस्य च विशुद्धज्ञानम् आवश्यकं भवति। यतः पृथिव्यां स्थानस्य अनुरोधेन अक्षांशः रेखांशाश्च परिवर्तिताः भवन्ति। दिनाङ्कानुरोधेन तिथ्यादीनां बेलान्तरक्रान्त्यादीनां च भिन्नत्वं लभ्यते। तस्मात् सूर्यादिज्ञाने वैकल्यं जायते। समयानुरोधेन लग्नादीनां च स्थितिः परिवर्तिता भवति। अतः अग्रिमप्रकारेणैव तेषां साधनं करणीयं। तदनन्तरं जन्मकुण्डलीद्वारा फलकथनार्थं चापि अनेकविधसिद्धान्तान् समालोड्य विश्लेषणं भवति। तेषु 12 भावाः, तद्विचारणीयविषयः, भावाधिपतयः, मेषादिराशयः, तेषाम् अधिपतयः, सूर्यादिग्रहाणाम् उच्चनीचमूलत्रिकोणादिज्ञानं, ग्रहराशीनां च दृष्टिविचारः, राशीनां चिरादिसंज्ञा, ग्रहाणां शत्रु सम मैत्रीविचारः, भावभावेशयोः सम्बन्धः, कारकग्रहादिविचारः, ग्रहाणां परस्परं क्षेत्रादिसम्बन्धः, भावस्थितिग्रहफलं, द्विग्रहादिफलं, योगायोगविचारः, ग्रह होरादिवर्गविचारः, दशान्तरदशाविचारः, गोचरविचारः, अष्टकवर्गविचारः प्रभृति अनेकविधविषयाः मुख्याः सन्ति। अग्रे केचन आवश्यकविषयाः स्फुटीक्रियन्ते। जन्मकुण्डली निर्माणप्रक्रियायाम् इष्टकालस्य महत्त्वपूर्णं स्थानं वर्तते। इष्टकाल नाम सूर्योदयात् जन्मसमयपर्यन्तम् अभिष्टकालपर्यन्तं वा यत् कालमानं तदेव सावनिष्टं। प्राचीनपरम्परानुसारेण कालमानमिदं घट्यात्मकं स्वीक्रियते। अत्र सूर्योदयज्ञानार्थं क्रान्तिसारिणीतः दिनाङ्कवशात् तद्दिवसस्य क्रान्तिं विज्ञाय तदनन्तरं चरसारिणीद्वारा अक्षांशक्रान्तांशाभ्यां तद्दिनस्य मिनिटात्मकं चरमानं ज्ञातव्यं। तच्चरस्य षड्होरात्मके काले अर्थात घंटात्मके काले संस्कारं करणीयं। तत्र उत्तरगोलार्धे भारतवर्षान्तर्गतं स्वस्थानस्य संस्थितिवशात् उत्तरस्यां क्रान्त्यां ऋणात्मकं, दक्षिणस्यां च क्रान्त्यां धनात्मकं संस्कारं जानीयात्। दक्षिणगोलार्धे तद्विपरीतः संस्कारो ज्ञेयः। तदा स्थानीय सूर्योदयकालमानम् आगमिष्यति। तदनन्तरं बेलान्तरसारिणीद्वारा तद्दिवसस्य बेलान्तरमानं ज्ञात्वा तस्मिन् रेखान्तरमानस्य संस्कारः करणीयः। रेखान्तरमानज्ञानार्थं स्वदेशस्य प्रामाणिकसमयस्य रेखांशज्ञानं करणीयं। यथा भारतवर्षस्य मानकमानम् इलाहाबादनिकषा 82 रेखांशानुसारेण स्वीकृतम् अस्ति। तर्हि प्रामाणिकरेखांश स्वस्थानीयरेखांशयोरन्तरं 4 मिनिटात्मककालः इत्यनेन संगुण्य रेखान्तरमानं ज्ञेयं। तदा वेलान्तररेखान्तरयोः संस्कारयोऽयं स्पष्टान्तरमानं भवति। अस्य स्पष्टान्तरसंस्कारस्य स्थानीय सूर्योदये संस्कारे सति भारतीयमानकसमयानुसारेण अर्थात्
इंडियन स्टैंडर्ड टाइम इत्यनुसारेण सूर्योदयकालः आगमिष्यति। क्रांतिसारणी, चरसारणी, बेलान्तरसारणी च परिशिष्टे सन्ति। ततः जन्मसमयात् तद्दिनस्य सूर्योदयकालमानं न्यूनीकरणेन घण्टात्मकः कालः समायाति। तन्मानं सार्धद्वयेन संगुणिते सति घट्यात्मकः इष्टकालः समागच्छति। अत्र इष्टकालसाधनस्य एकम् उदाहरणं प्रस्तूयते। यथा जुलै मासस्य 15 दिनाङ्के प्रातः 11:30 नई दिल्ली नगरे इष्टकालसाधनं करणीयम्। अतः सर्वप्रथमं तद्दिने सूर्योदयकालज्ञानार्थम् आयासः क्रियते। क्रान्तिसारणीतः जुलै मासस्य 15 दिनाङ्कस्य क्रान्त्यंशः 21 अंशः 34 कलाः अर्थात् उत्तराक्रांति अस्ति। दिल्ली नगरस्य अक्षांशः 28 अंशः 38 कलाः। अतः चरसारिण्यां दृष्टे सति दिल्ली नगरस्य क्रान्त्यंशे च चरमण्डात्मकः कालः वर्तते 44 अंशः 38 कलाः। एवमेव 29 अक्षांशे 20 क्रान्त्यंशे च चरमिनिटात्मकः कालः वर्तते 46 अंशः 33 कलाः। अनयोरन्तरम् 1 मिनिटात्मकं 55 सेकण्डात्मकम् अस्ति। अन्तरमिदं 6 कलासु लभ्यते। अस्माकं कृते 28 अक्षांशेषु अधिकानां 38 कलानां चरमिनिटात्मककालस्य आवश्यकता वर्तते। अतः त्रैराशिक अनुपातः क्रियते। यदि 6 कलासु इदं मिनिटात्मकम् अन्तरं लभ्यते तदा 38 कलासु किमिति लब्धि 38 कला संबंधी चरमानं भविष्यति। अत्र गणितकर्मणा स्वल्पान्तरात् 1 मिनिटं 13 सेकेण्डमितः कालमानं समायाति। अतः 20 क्रान्त्यंशस्य दिने 28 अक्षांशस्य चरकालः 44 अंशः 38 कलाः। अतः 20 क्रान्त्यंशस्य दिने 28 अक्षांशस्य चरकालः 44 38 च 38 कलानां चरकालः 1 मिनिटात्मकः 13 अंशात्मकः। अनयोर्योगः 28 अंशः 38 कलानाम् अक्षांशस्य 20 क्रान्त्यंशे सति चरमिनिटादिकालः 45 मिनिटात्मकः 51 सेकेण्डात्मकः। पुनः 28 अक्षांशे 22 क्रान्त्यंशे च चरमिनिटात्मकः कालः वर्तते 49 मिनिटात्मकः 37 सेकेण्डात्मकः। पुनः 28 अक्षांशे 23 क्रान्त्यंशे च चरमिनिटात्मकः कालः वर्तते 51 मिनिटात्मकः 45 अंशात्मकः। अनयोरन्तरं 2 मिनिटात्मकः 28 सेकेण्डात्मकस्य। अन्तरमिदं 6 कलासु लभ्यते। अस्माकं कृते 28 अक्षांशेषु अधिकानां 38 कलानां चरमिनिटात्मककालस्य आवश्यकता वर्तते। ततः त्रैराशिकानुपातः क्रियते। यदि 6 कलासु प्रायः 2 मिनिटात्मकम् अन्तरं लभ्यते तदा 38 कलासु किमिति लब्धि 38 कला संबंधी चरमानं भविष्यति। तत्र गणितकर्मणा प्राप्तं 1 मिनिटात्मकः 21 सेकेण्डात्मकः कालः। अतः 22 क्रान्त्यंशस्य दिने 28 अक्षांशस्य चरकालः पुनः यदि वयं सारिण्यां पश्यामः तर्हि समागच्छति 49 मिनिटात्मकः 37 सेकेण्डात्मकस्य। 38 कलानां चरकालः 1 मिनिटात्मकः 21 सेकेण्डात्मकस्य। अनयोर्योगः 28 अंशः 38 कलानाम् अक्षांशस्य 22 क्रान्त्यंशे सति चरमिनिटादिकालः 50 मिनिटात्मकः 58 सेकेण्डात्मकस्य। उपर्युक्त अनुपातद्वयेन 28 अंशः 38 कलानां कलाः अक्षांशस्य 20 क्रान्त्यंशे सति चरमिनिटादिकालः 45 मिनिटात्मकः 51 सेकेण्डात्मकः प्राप्तः। एवमेव 28 अंशः 38 कलाः इति अक्षांशस्य 22 क्रान्त्यंशे सति चरमिनिटादिकालः 50 मिनिटात्मकः 58 सेकेण्डात्मकः लब्धः। ततः अनयोरन्तरं द्व्यंशे अथवा 20 उत्तर 100 कलासु 5 मिनिटात्मकः 7 सेकेण्डात्मकस्य प्राप्तम्। 21 अंशे 34 कलायां च क्रान्त्यंश हेतु अपेक्षते 1 अंशः 34 कलासु च मिनिटात्मकं चरमानं। ततोनुपातः यदि 0, 2, 1 मिते कलासु इदं मिनिटात्मकम् अन्तरं लभ्यते तदा 1 कला 34 विकलासु च मिते किमिति लब्धि 34 कला संबंधी चरमानं भविष्यति। ततः सम्प्राप्तं मानं 1 मिनिटात्मकं 27 सेकेण्डात्मकं च। ततः 28 अंशः 38
कलाः इति अक्षांशस्य 20 चरमानं 45 मिनिटात्मकः 51 सेकेण्डात्मकः 34 कलासम्बन्धिचरमानं च 1 मिनिटात्मकः 27 सेकेण्डात्मकश्च अन्ययोर्योगः 47 मिनिटात्मकः 18 सेकेण्डमितः अभिष्टचरमानं भविष्यति। अस्य चरमानस्य संस्कारः 6 घण्टात्मकमाने ऋणात्मको भविष्यति। उत्तराक्षांशे उत्तरक्रान्तिंशत्वात् ततः स्थानीयसूर्योदयकालः 5 होरा 12 मिनिटात्मकः लभ्यते। तद्दिने बेलान्तरसारणीद्वारा 5 मिनिटात्मकः 43 मितः सेकेण्डात्मकः बेलान्तरमानं प्राप्यते। अत्र अनेन पञ्चाङ्गानुसारेण बेलान्तरस्य विपरीतसंस्कारः करणीयः, अर्थात् धनात्मके बेलान्तरे ऋणं कार्यं, ऋणात्मके बेलान्तरे च धनं कार्यं। ततः सम्प्राप्तः 5 होरात्मकः 18 सेकेण्डात्मकः कालः। दिल्लीनगरस्य रेखांशकः तथा च भारतीयमानकरेखांशयोः अनयोरन्तरं सम्प्राप्यते 5 अंशः 18 कलाः मितः। तच्चतुर्भिः संगुण्य 21 मिनिटात्मकः 12 सेकेण्डात्मकः रेखान्तरमानं भवति। अस्य रेखान्तरस्य विपरीतसंस्कारः करणीयः, तदा स्पष्टसूर्योदयकालः 5 होरात्मकः 39 सेकेण्डात्मकः भवति। तथा जन्मसमयः 11:30 प्रातः अस्ति। सूर्योदयः 5 होरात्मकः 39 मिनिटात्मकः कालः वर्तते। प्रातःकाले अनयोरन्तरं घण्टात्मकम् अन्तरं 5 होरात्मकः 51 सेकेण्डात्मकः 2:30 संगुणिते सति 14 घट्यात्मकः 37 फलात्मकः 30 विफलात्मकः इष्टकालः सम्प्राप्यते। तत्र इष्टकाले केचन ध्यातव्यविषयाः सन्ति। सर्वप्रथमं तु यदि सूर्योदयात् अनन्तरं मध्याह्ने आधुनिकघटियन्त्रानुसारं 12 घण्टा 59 मिनिटात्मकः 69 सेकेण्डमितः वादनपर्यन्तं जातकस्य जन्म स्यात् अथवा अभीष्टकालः स्यात्, तदा इष्टकालज्ञानार्थं जन्मसमयात् सूर्योदयमानं वियोजनेन 2.5 च संगुणनेन इष्टकालः समायाति। यथा पूर्वोक्तम् उदाहरणम् अस्ति। यदि सूर्योदयादनन्तरं मध्याह्ने आधुनिकघटियन्त्रानुसारेण 1वादनतः पूर्वमेव जातकस्य जन्म स्यात् अथवा अभीष्टकालः स्यात्, तदा इष्टकालज्ञानार्थं जन्मसमयात् सूर्योदयमानं वियोजनेन 2.5 च गुणनेन इष्टकालः समायाति। यथा पूर्वोक्तम् उदाहरणम् अस्ति। यदि आधुनिकघटियन्त्रानुसारेण मध्याह्ने 1वादनादनन्तरं रात्रौ 1वादनात् पूर्वमेव जातकस्य जन्म स्यात् अथवा अभीष्टकालः स्यात्, तदा इष्टकालज्ञानार्थं जन्मसमये 12 घण्टामितमानं संयोज्य तस्मात् सूर्योदयमानं वियोजनेन 2.5 च गुणनेन इष्टकालः समायाति। यथा उपर्युक्त उदाहरणे यदि जन्मकालः रात्रौ 8:30 स्यात्, तदा जन्मसमये 12 योजनेन 20 घट्यात्मकः कालः समायाति। अस्मात् सूर्योदयकालं वियोजनेन घण्टात्मकम् अन्तरं भवति 27 घट्यात्मकः 7:30 विफलात्मकः। यदि आधुनिकघटियन्त्रानुसारेण मध्यरात्रौ 1वादनात् अनन्तरं सूर्योदयात् पूर्वं जातकस्य जन्म स्यात् अथवा अभीष्टकालः स्यात्, तदा इष्टकालज्ञानार्थं जन्मसमये 14 घण्टामितमानं संयोज्य तस्मात् सूर्योदयमानं वियोजनेन 2.5 च गुणनेन इष्टकालः समायाति। अधुना सारणीद्वारा लग्नानयनस्य का प्रक्रिया वर्तते इति विषये किञ्चित् ज्ञास्यामः। लग्नसाधनं तु कुण्डलीनिर्माणार्थम् अत्यन्तम् आवश्यकं। तत्र लग्नानयनं विना कुण्डल्यां भावेषु राशिग्रहाणां स्थापनं न भवितुं शक्यते। तर्हि किं नाम लग्नम् इत्युच्यते। अस्मिन् प्रसङ्गे भास्कराचार्यः कथयति गोलाध्याये, यत्र लग्नपमण्डलं कुजे तद्गृहाद्यमिह लग्नमुच्यते प्राची इति। अर्थात् क्रान्तिवृत्तस्य यो भागः पूर्वक्षितिजे लगति तदेव लग्नं। लग्नस्य राशिः एव कुण्डल्यः प्रथमे स्थाने भावे वा स्थाप्यते। तत्र लग्नानयनार्थं तु पलभाद्वारा चरसाधनं कृत्वा स्वदेशीय उदयमानानि साध्यानि भवन्ति। तदनन्तरम् अनुपातादिना लग्नानयनं भवति। प्रक्रिया इयं सूक्ष्मा किन्तु श्रमसाध्या अस्ति। अतः सारणीद्वारा अल्पकाले एव लग्नानयनस्य प्रक्रिया अत्र प्रस्तूयते। तत्र सूत्रमस्ति, इष्टार्कराश्यंश तले घटीफलं
स्वाभीष्टनाडीफलसंयुतं च यद् राशिभागस्य तले स्थितं भवेत् तदेव लग्नं हि कलानुपातात्। अर्थात अभीष्ट दिनस्य अभीष्ट कालस्य स्पष्ट सूर्यस्य राशि अंशान विज्ञाय सारिण्यां तस्मिन् राश्यंश सम्मुख कोष्टके संप्राप्तान् घटीफल विपुलात्मकान् अंकान् विलिख्य तेषु इष्टकालस्य घटीफल विपुलानि योजयेत्। पुनः प्राप्तांकान् सारिण्यां दृष्ट्वा यस्मिन् राश्यंश सम्मुखे कोष्टके ते दृश्यन्ते तं राश्यंशं च लग्नस्य राश्यंशं विजानीयात्। कला विकलात्मकयोः मानरोरायनयनम् अनुपातेन कर्तव्यम्। यथोदाहरणं जुलाई मासस्य 15 दिनाङ्के प्रातः 11:30 स्पष्ट सूर्यः प्रदत्तम् अस्ति। द्विराशि 28 अंशः 23 कलाः 18 विकलात्मकः। इष्टकालः वर्तते 14 घट्यात्मकः 37.5 विपलात्मकः। तदा लग्नानयनम् अभिष्टम्। लग्नसारिण्यां मिथुन राशि 28 अंशे ये प्राप्तांकाः सन्ति ते सन्ति 16 अंशः 52 कलाः 16 विकलात्मकः। अग्रे 23 कला 18 विकलात्। एतेषां मानप्राप्त्यर्थम् आयासः। यदि एकस्मिन् अंशे 6 कलायां वा 11 फलात्मकः 28 विपलात्मकम् अन्तरं लभ्यते तदा 23 कला 18 विकलाश्च एतन्मिते किं तर्हि सम्प्राप्यते चतुःफलानि 27 विपलानि च। ततः 28 अंशे प्राप्तघट्यादिः तथा च 23 कला 18 विकलादिषु प्राप्तघट्यादिः अनयोर्योगः 16 घट्यात्मकः 55 विपलात्मकः 43 विपलात्मकस्य। तदनन्तरम् उपर्युक्तघट्यादिषु इष्टकालयोजनेन जातं 31 घट्यात्मकः कालः 31 घटेः 34 फलः 13 विपलानि। मानविदं लग्नसारिण्याम् अन्वेषणे सति कन्या राशिः 14 अंशैः 31 घटे 32 विपलादि मानं दृश्यते। अग्रिम अंशे ये घट्यादि मानानि सन्ति अनयोरन्तरं प्रायः 11.5 फलात्मकः लभ्यते। अस्माकम् अभिष्टघट्यादयः सन्ति 31 घटे 34 फलानि 13 विपलानि च। 14 अंशे प्राप्तघट्यादिभ्यः अन्तरं भवति 2 फलात्मकः 14 विपलात्मकः। अतः अनुपातः यदि एतन्मिते अन्तरे 6 कला लभ्यन्ते तदा 0 घटे 2 फले 13 विपले च अन्तरे किमिति सम्प्राप्तः 11 कलः 34 विकलाश्च। अन्तरमिदं कन्या राशि 14 अंशे योजनेन जातं लग्नं कन्या 14 अंशः 11 कलः 34 विकलः इति। अधुना पञ्चाङ्गमाध्यमेन कुण्डल्यां ग्रहस्थापनविधिः। तत्र लग्नस्य आनयाद् अनन्तरं 12 भावयुक्तं जन्माङ्गचक्रं निर्माय तस्मै प्रथमे स्थाने लग्नस्य राशिं स्थापयेत्। अनन्तरं द्वितीयादिभावेषु तदग्रिमराशिः क्रमेण स्थाप्यः। ततः पञ्चाङ्गस्थेन ग्रहस्पष्टीकरणानुसारेण जन्माङ्गचक्रे ग्रहः स्थापनीया। यथा विद्यापीठपञ्चाङ्गे प्रातः 6 घटे 27 वादनकाले दैनिकस्पष्टाग्रहाः प्रदत्ताः सन्ति। जुलाई मासस्य 15 दिनाङ्के प्रातः 11:30 तेषां ग्रहस्पष्टीकरणार्थम् अनुपातः करणीयः। तदर्थम् आयासः। जन्मकालः दैनिकस्पष्टग्रहाणां कालयोरन्तरम् अभिष्टकालान्तरं। तदा दिनद्वयस्य स्पष्टग्रहान्तरं तु स्पष्टग्रहगतिः भवतीति इति नियमानुसारेण जुलाई मासस्य 16 दिनाङ्के जुलाई मासस्य 15 दिनाङ्के च अनयोर् 6 घटे 27 फलात्मक वादनकाले स्पष्टसूर्ययोः अन्तरं 57 कलः 15 विकलः सूर्यस्य स्पष्टा गतिः भवति। ततोनुपातः यदि 24 होरात्मके काले इयं सूर्यस्पष्टगतिः प्राप्यते तदा 5 होरा 3 मिनिटात्मक होरात्मके अभिष्टकालान्तरे किं सम्प्राप्तः 12 कलः 3 विकलाश्च। मानमिदं जुलाई मासस्य 15 दिनाङ्के 6 होरा 27 मिनिटात्मके वादने स्पष्टसूर्ययोजनेन जन्मकालस्य स्पष्टसूर्यः जातः। एवमेव चन्द्रादिग्रहाणामपि स्पष्टीकरणं करणीयं। तत्र वक्रीग्रहे अभीष्टकालान्तरे प्राप्तमानं शोधयेत् इति विशेषः। यथा जन्माङ्गचक्र प्रदर्श्यते। लग्ने कन्याराशौ राहुः अस्ति, द्वितीयभावे तुलाराशिः वर्तते,
तृतीयस्थाने वृश्चिकराशौ शनिश्चरः विद्यते। चतुर्थभावे धनुराशि वर्तते। पंचमे भावे मकर राशि वर्तते। षष्ठे भावे कुंभ राशि वर्तते। सप्तमे भावे मीन राशि वर्तते। अष्टम भावे मेष राशि वर्तते। नवम भावे सूर्यचंद्र मंगल बुधाः एते चत्वारः ग्रहाः सन्ति। दशमे भावे मिथुन राशि वर्तते। एकादश भावे कर्क राशि वर्तते। द्वादश भावे गुरु शुक्रौ वर्तेते। जन्मपत्रिकायां यथा संचित कर्मानुसारेण युवायोग विचारः जन्मकुंडली माध्यमेन क्रियते तथा एव तेषां युवायुवानां प्राप्तिकालः प्रारब्धानुसारेण दशा माध्यमेन ज्ञायते। यतः ग्रहाः स्वदशान्तर्दशा विपाके एवं कुंडल्यां स्वस्थितिवशादेव शुभाशुभफलं प्रेक्षन्ति। तत्र बृहत्पाराशर होराशास्त्र प्रभृतिषु ग्रन्थेषु अनेकविध दशाः कथिताः सन्ति। तेष्वपि विंशोत्तरीदशायाः प्राधान्यत्वेन अत्र तस्यानयनं प्रदर्श्यते। विंशोत्तरीदशा तु नक्षत्रक्षेत्री संज्ञया अपि ज्ञायते। तत्र चन्द्राधिष्ठितनक्षत्रानुसारेण विंशोत्तरीदशायां जन्मकाले ग्रहदशा विज्ञायते। तत्र सूर्यस्य षड्मितानि दशावर्षाणि सन्ति। चन्द्रस्य दशमितानि, भौमस्य सप्तमितानि, राहुः अष्टादशमितानि, गुरोः षोडशमितानि, शनिश्चरस्य एकोनविंशतिमितानि, बुधस्य सप्तदशमितानि, केतुः सप्तमितानि, शुक्रस्य च विंशतिमितानि दशावर्षाणि सन्ति। तत्र गणना कृत्तिकातः प्रारभ्यते। तत्र कृत्तिका, उत्तरा, फाल्गुनी, उत्तराषाढ़ नक्षत्राणि यदि जन्मनक्षत्राणि स्युः तदा सूर्यस्य दशा। एवमेव रोहिणी, हस्त, श्रवण नक्षत्राणि यदि जन्मनक्षत्राणि स्युः तर्हि चन्द्रस्य दशा ज्ञेया। मृगशिरा, चित्रा, धनिष्ठा नक्षत्राणि स्युः तदा भौमस्य ग्रहदशा ज्ञेया। एवमेव आर्द्रा, स्वाति, शतभिषा एतानि नक्षत्राणि राहुदशा संसूचयन्ति। पुनर्वसु, विशाखा, पुरा, भाद्रपदा एतानि नक्षत्राणि गुरोः दशाः संसूचयन्ति। पुष्य, अनुराधा, उत्तरा, भाद्रपदा शनिश्चरस्य ग्रहदशाः संसूचयन्ति। आश्लेषा, ज्येष्ठा, रेवती एतानि नक्षत्राणि बुधस्य दशा संसूचयन्ति। मघा, मूल, अश्विनी एतानि नक्षत्राणि केतुः दशा संसूचयन्ति। पूर्वा, फाल्गुनी, पूर्वाषाढ़ा, भरणी एतानि नक्षत्राणि शुक्रस्य। ततः यथा पूर्वोक्त उदाहरणानुसारेण जातकस्य जन्मनक्षत्रं तु आर्द्रा अस्ति, अतः जन्मसमये तस्य राहुदशा आसीत् इति ज्ञेयं। ततः राहुदशा तु 18 वर्षपर्यन्तम् अस्ति। 18 वर्षे कियन्मितानि वर्षाणि भुक्तदशारूपे जन्मतः पूर्वे व्यतीतानि, जन्मनः अनन्तरं कियन्मितानि वर्षाणि दशायाः भोग्यानि सन्ति इति ज्ञानार्थं तत्र नक्षत्रस्य भुक्तभोग्यमानयनं क्रियते। पञ्चाङ्गपत्रके 20 घट्यः 15 फलानि जन्मनक्षत्रस्य आर्द्रायाः समाप्तिमानम् अस्ति। तत्रैव 18 घटयः 42 फलानि गतनक्षत्रस्य मृगशिरायाः मानम् अस्ति। इष्टकालस्तु 14 घट्यात्मकः 37 फलात्मकः वर्तते। ततः गतर्क्षनाडी कर्षेश शुद्धा इति भयात् भवोगनायनासूत्रानुसारेण 6 घटितः गतनक्षत्रं मानं विहाय तं स्थानद्वये संस्थापयेत्। एकस्मिन् स्तरे तस्मिन् इष्टकालं योजयेत्, तत्तु भयात्मानं स्यात्। अपरस्थले तस्मिन् माने जन्मनक्षत्रमानं योजयेत्, तत्तु भभोगमानं ज्ञेयं। ततः भयात्मानं ग्रहदशावर्षे संगुण्य भभोगमानेन विभाजिते सति दशायाः भुक्तवर्षाणि भवन्ति। यथा प्रकृत उदाहरणे राहो भोग्यदशावर्षाणि सन्ति। 1 वर्षात्मकं 18 मासः 29 दिनानि 23 घट्यात्मकः 56 फलात्मकस्य। अर्थात् जन्मतः एतानि वर्षाणि राहु महादशा भविष्यति। तदग्रे 16 वर्षमितं गुरुः दशा, तदग्रे 19 परिमितं शनेः दशा, पुनश्चाग्रे क्रमशः 7 वर्षाणि यावत् बुधस्य, 7 वर्षपर्यन्तं केतुः, 20 वर्षपर्यन्तं शुक्रस्य, 6 वर्षपर्यन्तं सूर्यस्य, 10 वर्षमितं चन्द्रस्य, 7 वर्षपर्यन्तं च भौमस्य दशा भविष्यति। तदनन्तरं पुनः दशा हता कार्या दशविर्भागमाहरेत्, यल्लब्धं सुभविन्मासस्त्रिंशत्निघ्नं दिनं भवेत् इत्यनुसारेण एकैकस्य ग्रहस्य दशान्तर्गतः नवग्रहाणाम् अन्तर्दशा अपि भवति। तथा गां तरति इति गोचरः, अर्थात् आकाशे चरन्ति ये ते ग्रहाः वस्तुतः आकाशे भ्राम्यमाणानां ग्रहाणां या तात्कालिकी स्थितिः सा एव गोचरशब्देन ज्योतिषशास्त्रे प्रसिद्धः। तत्र जन्मकाले ग्रहस्थितिः तु जन्माङ्गचक्रे भवति, परन्तु प्रतिक्षणं ग्रहस्थितिः परिवर्तते। यदा जातकः जीवनपथे अग्रे सरति तदा जीवने समागतदुःखानां निराकरणाय स यतते। तस्य वर्तमानकालस्य या ग्रहस्थितिः
आकाशे भवति सा एव तमपि अवश्यमेव प्रभावितं करोति। अतः तज्ज्ञानार्थं गोचरग्रहविमर्शः क्रियते। तत्र गोचरग्रहविमर्शाय अनेकविधविधयः सन्ति। तेषु जन्माङ्गचक्रस्थस्य जन्मराशिं गोचरलग्नं स्वीकृत्य तात्कालिकग्रहस्थितिस्थापनवशात् शुभाशुभज्ञानम् अधिकं प्रसिद्धम् अस्ति। तत्र जन्मराशितः चतुर्थाष्टम द्वादश राशिषु सस्यता ग्रहाः प्रायः कष्टकारिणा भवन्ति। जन्मराशितः शनिः गोचरवशात् तस्मिन्नेव राशौ द्वादशस्थाने द्वितीयस्थाने वा स्यात् तदा जातकः शनिना विशेषरूपेण प्रभावितो भवति। इदमेव शनिः सार्धसप्तवर्षमिति नाम्ना प्रसिद्धं। तथैव शनिः यस्मिन् राशौ अवस्थितः तस्मात् षष्ठदशमस्तराशि अपि तेन प्रभावितो भवतः। अनेन प्रकारेण अष्टकवर्गप्रश्नलग्नादिभिरपि शुभाशुभविचारो भवति। अस्मिन् पाठ्यांशे ज्योतिषशास्त्रस्य सामान्यपरिचयपूर्वकं जन्मकुण्डलिका निर्माणाय इष्टकालसाधनं, सारणीतः लग्नानयनस्य विधिः, दशाज्ञानं, तत्र विंशोत्तरी दशायाः आनयनविधिः, अपि च ग्रहगोचरवशात् कथं शुभाशुभं ज्ञेयम् इति विषये चर्चा जाता। मन्ये अनेन पाठेन कुण्डलीनिर्माणस्य या संक्षिप्तविधिः वर्तते तस्य ज्ञानं जातम्। अन्ते सर्वेषां कृते धन्यवादः।